ॐ श्री गणेशाय नमः। अथ श्री महाकाल शनि मृत्युंजय स्तोत्र। ॐ महाकाल शनि मृत्युंजयाय नमः। नीलाद्रि शोभाञ्चित दिव्यमूर्तिः खड्गो त्रिदण्डी शरचापहस्तः शम्भुर्महाकाल शनिः पुरारिर् जयत्यशेषासुरनाशकारी मेरो पृष्ठे समासेनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्धितं। पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारक अल्पमृत्युविनाशाय यत्त्वया पूर्वसूचितम् तदेव त्वं महाबाहो लोकानां हितकारकम्। तव मूर्ति प्रभेदस्य महाकालस्य साम्प्रतम् शनिर्मृत्युञ्जय स्तोत्रम् ब्रूहि मे नेत्रजन्मनः अकाल मृत्युहरण मपमृत्यु निवारण। शनिमन्त्र प्रभेदाये तैर्युक्तं यतस्तवं शुभम् प्रतिनाम चतुर्थन्तं नमोऽन्तं मनुनायुतं। श्रीशङ्कर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद् गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जय स्तोत्रम् प्रवक्ष्यामि तवधुना सर्वमङ्गलमाङ्गल्यम् सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्विनिवारणं शरीरारोग्यकरणं मायुर्वृद्धिकरं नृणाम्। यदि भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वतन्त्रेषु तच्छृणुस्व महेश्वरी। ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् महोग्रं मूर्ध्नि विन्यस्य मुखे वैवस्वतं न्यसेत् गले तु विन्यसेन मन्दं बाह्वोर्महाग्रहं न्यसेत् हृदि न्यसेन महाकालं गुह्ये कृशतनुं न्यसेत् जान्वो मृदुत्तचरं न्यस्य पादयोस्तु शनैश्चरम्। एवं न्यासविधि कृत्वा पश्चात्कालात्मनः शनेः न्यासं ध्यानं प्रवक्ष्यामि तनौ श्यार्वा पठेन्नरः कल्पादियुगभेदाश्च कराङ्गन्यासरूपिणः कालात्मनो नसेर्गात्रे मृत्युञ्जय नमोऽस्तुते। मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः। भावयेत् प्रभवाब्दब्दान् शीर्षे कालजिते नमः। नमस्ते नित्यसेव्याय विन्यसेदयने भ्रुवोः सौरये च नमस्तेस्तु दण्डयोर्विन्यसेद्रतून्। श्रावणं भावयेत् दक्ष्णोर्नमः कृष्णनिभाय च महोग्राय नमो भार्द्रम् तथा श्रवणयोर्न्यसेत् नमो वै दुर्निरीक्ष्याय चाश्विनं विन्यसेन मुखे नमो नीलमयोखाय ग्रीवायां कार्तिकं न्यसेत् मार्गशीर्षि न्यसेत् बाह्वोर्महारौद्राय ते नमः। ऊर्ध्वलोकनिवासाय पौषं तु हृदये न्यसेत् नमः। कालप्रबोधाय माघं वै चोदरे न्यसेत् मन्दगाय नमो मेढे न्यसेर्द्वफाल्गुनं तथा पूर्वोऽन्यसेत् चैत्रमासं नमः शिवोऽस्वभाय च वैशाखं विन्यसेज्ज्वान्वोर्नमः संवर्तकाय च जङ्गयोर्भावज्येष्ठं भैरवाय नमस्तथा आषाढं पद्योश्चैव शनये च नमस्तथा कृष्णपक्षं च क्रूराय नमः आपादमस्तके न्यसेदार्शीर्षत्पादान्ते शुक्लपक्षं ग्रहाय च नैसेन मूलं पादयोश्च ग्रहाय शनये नमः। नमः सर्वजिते चैव तोयं सर्वाङ्गुलौ न्यसेत् न्यसेर्गुल्फद्वये विश्वं नमः शुष्कतराय च विष्णुभं भावगेज्जङ्घो भये शिष्टतमाय ते जानुद्वये धनिष्ठां च न्यसेत् कृष्णरुचे नमः। ओरोद्वये वारुणार्ण्य न्यसेत् कालभृते नमः।
पूर्वभाद्रं न्यसेन्मेढे जटाजूटधराय च पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा रेवतीं च न्यसेन्नाभो नमो मन्दचराय च गर्भदेशेन सेद्यस्त्रं नमः श्यामतराय च नमो भोगिस्रजे नित्यं यममस्तनयुगे न्यसेत् नेसत्कृत्तिकां हृदये नमस्तेलप्रियाय च रोहिणीं भावयेद्धस्ते नमस्ते खड्गधारिणे मृगं न्यसेतद्वाम हस्ते त्रिदण्डोल्लसिताय च दक्षोर्ध्वभावयेद्रौद्रं नमो वै बाणधारिणे पुनर्सोद्ध्वमूर्ध्व नमो वै चापधारिणे तिष्यं न्यसेद्दक्षबाहौ नमस्ते हरमन्यवे सार्पं न्यसेद्वामबाहौ चोग्रचापायते नमः मघां विभावयेत्कण्ठे नमस्ते भस्मधारिणे मुखे न्यसेद्भर्गक्ष च नमः क्रूरग्रहाय च भावयेद्दक्षिणासाय मर्यमाणश्च योगिने भावयेद्वामनासायां हस्तर्क्ष्यं धारिणे नमः त्वाष्ट्रं न्यसेक्षक्षकर्णे कृसन्रान्न प्रियायते स्वातिं न्येसद्वामकर्णे नमो ब्रह्ममयायते विशाखां च दक्षनेत्रे नमस्ते ज्ञानदृष्टये मैत्रं न्यसेद्वामनेत्रे नमोऽन्धलोचनायते शाक्रं न्यसेच्च शिरसि नमः संवर्तकाय च विष्कुम्भं भावयेच्छीर्षे सन्धौ कालायते नमः प्रीतियोगं भ्रुवोः सन्धौ महामन्दं नमोऽस्तु ते नेत्रयोः सन्ध्यावायुस्म द्योगं भीष्मायते नमः सौभाग्यं भावयेन्नासा सन्धौ फलाशनाय च शोभनं भावयेत्कर्णे सन्धौ पिण्यात्मने नमः नमः कृष्णयातिगण्डं हनुसन्धौ विभावयेत् नमो निर्मांसदेहाय शुकर्माणं शिरोधरे धृतिं न्यसेद्दक्षबाहौ पृष्ठे छायासुताय च तन्मूलसन्धौ शूलं च न्यसेदुग्रायते नमः तत्कूर्परे न्यसेद्दङ्गे नित्यानन्दायते नमः वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत् ध्रुवं तङ्गुलीस्मूलसन्धौ कृष्णायते नमः व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च हर्षणं तन्मूलसन्धौ भूतसन्तापिने नमः तत्कूर्परे न्यसेद्वज्रं सानन्दाय नमोऽस्तु ते सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्नये नमः व्यतिपातं कराग्रेषु न्यसेत्कालकृते नमः वरीयान्सं दक्षपार्श्व सन्धौ कालात्मने नमः परिघं भावयेद्वाम पार्श्वसन्धौ नमोऽस्तु ते न्यसेद्दक्षोरुसन्धौ च शिवं वैकालसाक्षिणे तज्जानौ भावयेत्सिद्धिं महादेहायते नमः साध्यं न्यसेच्च तर्गुल्फा सन्धौ घोरायते नमः न्यसेत्तङ्गुली सन्धौ शुभं रौद्रायते नमः न्यसेद्वामारुसन्धौ च शुक्लकालविदे नमः ब्रह्मयोगं च तज्जानो न्यसेत्सद्योगिने नमः इन्द्रं तर्गुल्फसन्धौ च योगाधीशायते नमः न्यसेत्तदङ्गुली सन्धौ नमो भव्याय वैधृतिं चर्मणि भवकर्णं भावयेद्दज्जने नमः बालवं भावयेद्रक्ते संहारक नमोऽस्तु ते कौलवं भावयेद्दस्त्रे नमस्ते सर्वभक्षणे तैत्तिलं भावये नमसि आममांसप्रियायते करं न्यसेद्वपायां च सर्वग्रासायते नमः न्यसेद्वणिजं मज्जायां सर्वान्तक नमोऽस्तु ते वीर्ये विभावयेद्विष्टिं नमो मन्युग्रतेजसे रुद्रमित्र पितृवसु वारिण्येताश्च पञ्च च मुहूर्ताश्च दक्षपाद नखेषु भावयेन्नमः खगेशाय च खस्थाय खेचराय स्वरूपिणे पुरोहुतशक्तमखे विश्ववेधो विधुस्तथा मुहूर्ताश्च वामपाद नखेषु भावयेन्नमः सत्यव्रताय सत्याय नित्यसत्याय ते नमः सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते वह्निनक्तञ्चराश्चैव वरुणार्य मयूरोर्कान् मुहूर्ताश्च दक्षहस्त
नखेषु भावगे नमः लग्नोदयाय दीर्घाय मार्गिणे दक्ष दृष्टये वक्राय चातिक्रूराय नमस्ते वामदृष्टये वामहस्त नखेष्वन्त्य वर्णेशाय नमोस्तुते गिरिशाहिर्बुद्ध्य पूषाज पस्पदृष्टाश्च भावगे राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे राशिनाथाय राशीनां फलदात्रे नमोस्तुते यमाग्ने चन्द्राद्यतिज विधात्रिश्च विभावगे ऊर्ध्वं हस्त दक्षनखे वत्यकालाय ते नमः तुलोचस्थाय सौम्याय नक्रकुम्भग्रहाय च समीरत्पष्टजीवाश्च विष्णुतिग्माद्युतिन्यसेत् ऊर्ध्ववामहस्त नखेष्वन्यग्रह निवारिणे तुष्टाय च वरिष्ठाय नमो राहुसखाय च रविवारं ललाटे च न्यसेत् भीमदृशे नमः सोमवारं न्यसेत् दास्ये नमो मृतप्रियाय च भामवारं न्यसेत् स्वान्ते नमो ब्रह्मस्वरूपिणे मेढं न्यसेत् सौम्यवारं नमो जीवस्वरूपिणे वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे भृगुवारं मलद्वारे नमः प्रलयकारिणे पादयोः शनिवारं च निर्मांसाय नमोस्तुते घटिकानसेत् केशेषु नमस्ते सूक्ष्मरूपिणे कालरूपिन्नमस्तेस्तु सर्वपापप्रणाशकः त्रिपुरस्य वदार्थाय शम्भुजाताय ते नमः नमः कालशरीराय कालनुन्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषादि महाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दातारं सर्वभव्यानां भक्तानामभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं हर्तारं ग्रहजातानां फलानामककारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं सर्वेषामेव भूतानां सुखदं शान्तम् अव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं अकालमृत्युहरणं अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालरूपेण संसारं भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दुर्निरीक्ष्य स्थूलरूपं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालस्य वशगाः सर्वे न कालः कस्यचिद् वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं कालदेव जगत् सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवता चण्डीशो रुद्रडाकिन्या क्रान्तश्चण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः चण्डीश शुकसंयुक्तो जिह्वया ललितः पुनः शतजस्तामसेषोभिः स्थिरात्मा विद्युतायुतः नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यन्तेष्टोत्तरशतं मनुमेरं जपेन्नरः यः पठेत् शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्योर्भयं नैव शतवर्षावधिप्रिये ज्वराः सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुकाः दिवा सौरीं स्मरेत्रात्रौ महाकालं यजन् पठेत् जन्मर्क्षे च यदा सौरिर्जपेदेत्तः वेदगे वामवेदे वा जपेद्वर्धसहस्रकं द्वितीये द्वादशे मन्दे तनो वाचाष्टमेऽपि वा तत्तद्राशो भवेद्यावत् पठेत्तावद्दिना विधि चतुर्थे दशमे वापि सप्तमे नौ पञ्चमे गोचरे जन्मलग्नेषे
दशाश्वन्तरदशासु च गुरुलाघवज्ञानेन पठेदावृत्य संख्यया शतमेकं त्रयमवाथ शतयुग्मं कथाचन आपदस्तस्य नश्यन्ति पापानि च जयं भवेत् महाकाललया पीठे यथवा जलसन्निधौ पुण्यक्षेत्रे सत्थमूले तैलकुम्भाग्रतो गृहे नियमेनैक भक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहं परं स्वस्त्ययनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधं कालक्रमेण कथितं न्यासक्रम समन्वितं प्रातः काले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयं नाग्नितो न जलाद्वायोर्देशे देशान्तरेऽथवा नाकाले मरणं तेषां नापमृत्युभयं भवेत् आयुर्वर्षशतं शाग्रं भवन्ति चिरजीविनः नातः परतरं स्तोत्रं शनितुष्टिकरं महत शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मनो हितं कथनीयं महादेवी नैवा भक्तस्य कस्यचित्। ॐ महाकाल शनि मृत्युञ्जयाय नमः। नीलाद्रिशोभाञ्चित दिव्यमूर्तिः खड्गो त्रिदण्डी शरचापहस्तः शम्भुर्महाकाल शनिः पुरारिर् जयत्यशेषासुरनाशकारी मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्धितं पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारकम् अल्पमृत्युविनाशाय यत्त्वया पूर्वसूचितम् तदेव त्वं महाबाहो लोकानां हितकारकम् तव मूर्तिप्रभेदस्य महाकालस्य साम्प्रतम् शनिर्मृत्युञ्जयस्तोत्रम् ब्रूहि मे नेत्रजन्मनः अकाल मृत्युहरण अपमृत्यो निवारण शनिमन्त्र प्रभेदाये तैर्युक्तं यतस्तवं शुभं प्रतिनाम चतुर्थन्तं नमोऽन्तं मनुनायुतं श्रीशंकर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद् गुह्यतमं दिव्यं सर्वलोकोपकारकम् शनिमृत्युञ्जयस्तोत्रम् प्रवक्ष्यामि तवधुना सर्वमङ्गलमाङ्गल्यम् सर्वशत्रुविमर्दनम् सर्वरोगप्रशमनम् सर्वापद्विनिवारणम् शरीरारोग्यकरणम् आयुर्वृद्धिकरम् नृणाम् यदि भक्तासि मे गौरी गोपनीयम् प्रयत्नतः गोपितं सर्वतन्त्रेषु तच्छृणुस्व महेश्वरी ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् महोग्रं मूर्ध्नि विन्यस्य मुखे वैवस्वतं न्यसेत् गले तु विन्यसेन मन्दं बाह्वोर्महाग्रहं न्यसेत् हृदि न्यसेन महाकालं गुह्ये कृशतनुं न्यसेत् जान्वो मृडुत्तचरं न्यस्य पादयोस्तोषणेश्चरम् एवं न्यासविधि कृत्वा पश्चात् कालात्मनः शने न्यासं ध्यानं प्रवक्ष्यामि तनौ श्यार्वा पठेन्नरः कल्पादियुगभेदाश्च कराङ्गन्यासरूपिणः कालात्मनो नसेर्गात्रे मृत्युञ्जय नमोऽस्तुते मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः भावयेत् प्रभवाब्दब्दान् शीर्षे कालजिते नमः नमस्ते नित्यसेव्याय विन्यसेदयने भ्रुवोः सौरगे च नमस्तेस्तु गण्डयोर्विन्यसेद्रतून् श्रावणं भावयेत् दक्ष्णोर्नमः कृष्णनिभाय च महोग्राय नमो भार्द्रम् तथा श्रवणयोर्न्यसेत् नमो वै दुर्निरीक्ष्याय चाश्विनं विन्यसेन्मुखे नमो नीलमयूखाय ग्रीवायां कार्तिकं न्यसेत् मार्गशीर्ष न्यसेत् बाह्वोर् महारौद्राय ते नमः
ऊर्ध्वलोक निवासाय पाशं तु हृदये न्यसेत् नमः कालप्रबोधाय माघमुवैचोदरे न्यसेत् मन्दगाय नमो मेढे न्यसेर्द्वफाल्गुनं तथा ऊर्वोन्यसेच्चैत्रमासं नमः शिवोऽस्वभाय च वैशाखं विन्यसेज्वान्वोर् नमः संवर्तकाय च जङ्गयोर्भावज्येष्ठं भैरवाय नमस्तथा आषाढं पद्योश्चैव शनये च नमस्तथा कृष्णपक्षं च क्रूराय नमः आपादमस्तके न्यसेदार्षेर्सत्पादान्ते शुक्लपक्षं ग्रहाय च नैसेन्मूलं पादयोश्च ग्रहाय शनये नमः नमः सर्वजिते चैव तोयं सर्वाङ्गुलौ न्यसेत् न्यसेर्गुल्फद्वये विश्वं नमः शुष्कतराय च विष्णुभं भावगे जङ्घो भये शिष्टतमायते जानुद्वये धनिष्ठां च न्यसेत् कृष्णरुचे नमः ओरोद्वये वारुणार्ण्य न्यसेत् कालभृते नमः पूर्वभाद्रं न्यसेन्मेढे जटाजूटधराय च पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा रेवतीं च न्यसेन्नाभो नमो मन्दचराय च गर्भदेशे न्यसेद्यस्त्रं नमः श्यामतराय च नमो भोगिस्रजे नित्यं यममस्तनयुगे न्यसेत् नेसत्कृत्तिकां हृदये नमस्तेलप्रियाय च रोहिणीं भावयेद्धस्ते नमस्ते खड्गधारिणे मृगं न्यसेतद्वाम हस्ते त्रिदण्डोल्लसिताय च दक्षोर्ध्वभावयेद्रौद्रं नमो वै बाणधारिणे पुनरसोद्वमूर्ध्व नमो वै चापधारिणे तिष्यं न्यसेद्दक्षबाहौ नमस्ते हरमन्यवे सार्पं न्यसेद्वामबाहौ चोग्रचापायते नमः मघां विभावयेत्कण्ठे नमस्ते भस्मधारिणे मुखे न्यसेद्भर्गक्ष च नमः क्रूरग्रहाय च भावयेद्दक्षनासाय मर्यमाणश्च योगिने भावयेद्वामनासायां हस्तर्क्ष्यं धारिणे नमः त्वाष्ट्रं न्यसेक्षक्षकर्णे कृसन्द्रान्नप्रियायते स्वातिं न्येसद्वामकर्णे नमो ब्रह्ममयायते विशाखां च दक्षनेत्रे नमस्ते ज्ञानदृष्टये मैत्रं न्यसेद्वामनेत्रे नमोऽन्धलोचनायते शाक्रं न्यसेच्च शिरसि नमः संवर्तकाय च विष्कुम्भं भावयेच्छीर्षे सन्धौ कालायते नमः प्रीतियोगं भ्रुवोः सन्धौ महामन्दं नमोऽस्तु ते नेत्रयोः सन्ध्यावायुस्म द्योगं भीष्मायते नमः सौभाग्यं भावयेन्नासा सन्धौ फलाशनाय च शोभनं भावयेत्कर्णे सन्धौ पिण्यात्मने नमः नमः कृष्णयाति गण्डं हनुसन्धौ विभावयेत् नमो निर्मांसदेहाय सुकर्माणं शिरोधरे धृतिं न्यसेद्दक्षबाहौ पृष्ठे छायासुताय च तन्मूलसन्धौ शूलं च न्यसेदुग्रायते नमः तत्कूर्परे न्यसेद्दण्डे नित्यानन्दायते नमः वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत् ध्रुवं तङ्गुलीस्मूलसन्धौ कृष्णायते नमः व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च हर्षणं तन्मूलसन्धौ बुधसन्तापिने नमः तत्कूर्परे न्यसेद्वज्रं सानन्दाय नमोऽस्तु ते सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्नये नमः व्यतिपातं कराग्रेषु न्यसेत्कालकृते नमः वरीयांसं दक्ष्यपार्श्व सन्धौ कालात्मने नमः परिघं भावयेद्वाम पार्श्वसन्धौ नमोऽस्तु ते न्यसेद्दक्षोरुसन्धौ च शिवं वैकालसाक्षिणे तज्जानौ भावयेत्सिद्धिं महादेहायते नमः साध्यं न्यसेच्च तद्गुल्फा सन्धौ घोरायते नमः न्यसेत्तङ्गुली सन्धौ शुभं रौद्रायते नमः न्यसेद्वामारुसन्धौ च शुक्लकालविदे नमः ब्रह्मयोगं च तज्जानो न्यसेत्सद्योगिने नमः इन्द्रं तद्गुल्फसन्धौ च योगाधीशायते नमः न्यसेतद्दङ्गुली सन्धौ
नमो भव्याय वैधृतिं चर्मणि भवकर्णं भावगेद्दज्जने नमः बालवं भावगेद्रक्ते संहारक नमोस्तुते कौलवं भावगेद्दस्त्रे नमस्ते सर्वभक्षणे तैत्तिलं भावगे नमसि आममांसप्रियायते गरं न्यसेद्वपायां च सर्वग्रासायते नमः न्यसेद्वणिजं मज्जायां सर्वान्तक नमोस्तुते वीर्ये विभावगे द्विष्टिं नमो मन्युग्रतेजसे रुद्रमित्रपितृवसु वारिण्येताश्च पञ्च च मुहूर्ताश्च दक्षपाद नखेषु भावगे नमः खगेशाय च खस्थाय खेचराय स्वरूपिणे पुरोहुत शक्तमखे विश्ववेदो विधोस्तथा मुहूर्ताश्च वामपाद नखेषु भावगे नमः सत्यव्रताय सत्याय नित्यसत्याय ते नमः सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोस्तुते वह्निनक्तञ्चराश्चैव वरुणार्य मयूरोर्कान् मुहूर्ताश्च दक्षहस्ता नखेषु भावगे नमः लग्नोदयाय दीर्घाय मार्गिणे दक्ष दृष्टये वक्राय चातिक्रूराय नमस्ते वामदृष्टये वामहस्त नखेष्वन्त्य वर्णेशाय नमोस्तुते गिरिशागिर्बुद्ध्यपूषाज पस्पदृष्टाश्च भावगे राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे राशिनाथाय राशीनां फलदात्रे नमोस्तुते यमाग्ने चन्द्राद्यतिज विधातृश्च विभावगे ऊर्ध्वं हस्त दक्षनखे वत्यकालाय ते नमः तुलोचस्थाय सौम्याय नक्रकुम्भग्रहाय च समीरत्पष्टजीवाश्च विष्णुतिग्माद्युतिन्यसेत् ऊर्ध्ववामहस्त नखेष्वन्यग्रह निवारिणे तुष्टाय च वरिष्ठाय नमो राहुसखाय च रविवारं ललाटे च न्यसेत् भीमदृशे नमः सोमवारं न्यसेदास्ये नमो मृतप्रियाय च भामवारं न्यसेत् स्वान्ते नमो ब्रह्मस्वरूपिणे मेढं न्यसेत् सौम्यवारं नमो जीवस्वरूपिणे वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे भृगुवारं मलद्वारे नमः प्रलयकारिणे पादयोः शनिवारं च निर्मांसाय नमोस्तुते घटिका न्यसेत् केशेषु नमस्ते सूक्ष्मरूपिणे कालरूपिन्नमस्तेस्तु सर्वपापप्रणाशकः त्रिपुरस्य वदार्थाय शम्भुजाताय ते नमः नमः कालशरीराय कालनुन्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषादे महाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दातारं सर्वभव्यानां भक्तानामभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं सर्वेषामेव भूतानां सुखदं शान्तम् अव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं अकालमृत्युहरणं अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दुर्निरीक्ष्य स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालस्य वशगाः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं कालदेव जगत् सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा
आत्माग्रहदेवता चण्डीशो रुद्रडाकिन्या क्रान्तश्चण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः चण्डीश शुकसंयुक्तो जिह्वया ललितः पुनः शतजस्तामसी शोभि स्थिरात्मा विद्युतायुतः नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यन्तेष्टोत्तरशतं मनुमेनं जपेन्नरः यः पठेत् शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्योर्भयं नैव शतवर्षावधिप्रिये ज्वराः सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुकाः दिवा सौरीं स्मरेत् रात्रौ महाकालं यजन् पठेत् जन्मर्क्षे च यदा सौरिर्जपेदेत्तत्सहस्रकम् वेदगे वामवेदे वा जपेद्वर्धसहस्रकम् द्वितीये द्वादशे मन्दे तनो वाचाष्टमेऽपि वा तत्तद्राशो भवेद्यावत् पठेत्तावद्दिनाविधि चतुर्थे दशमे वापि सप्तमे नौ पञ्चमे गोचरे जन्मलग्नेशे दशाश्वन्तरदशासु च गुरुलाघवज्ञानेन पठेदावृत्तिसङ्ख्यया शतमेकं त्रयमवाथ शतयुग्मं कदाचन आपदस्तस्य नश्यन्ति पापानि च जयं भवेत् महाकाललयापीठे यथवा जलसन्निधौ पुण्यक्षेत्रे सत्त्वमूले तैलकुम्भाग्रतो गृहे नियमेनेकभक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहं परम स्वस्त्ययनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधां कालक्रमेण कथितं न्यासक्रमसमन्वितं प्रातः काले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयं नाग्नितो न जलाद्वायोर्देशे देशान्तरेऽथवा नाकाले मरणं तेषां नापमृत्युभयं भवेत् आयुर्वर्षशतमशाग्रम् भवन्ते चिरजीविनः नातः परतरं स्तोत्रं शनितुष्टीकरं महत शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मनो हितं कथनीयं महादेवी नैवा भक्तस्य कस्यचित् ॐ महाकाल शनि मृत्युञ्जयाय नमः नीलाद्रेशोभाञ्चित दिव्यमूर्तिः खड्गो त्रिदण्डी शरचापहस्तः शम्भुर्महाकाल शनिः पुरारिर्जयत्यशेषासुरनाशकारी मेरुपृष्ठे समासेनं सामरस्ये स्थितं शिवम् प्रणम्य शिरसा गौरी पृच्छति स्म जगद्धिताम् पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारकम् अल्पमृत्युविनाशाय यत्त्वया पूर्वसूचितम् तदेव त्वं महाबाहो लोकानां हितकारकम् तौ मूर्ति प्रभेदस्य महाकालस्य साम्प्रतम् शनेर्मृत्युञ्जयस्तोत्रम् ब्रूहि मे नेत्रजन्मनः अकाल मृत्युहरण अपमृत्यो निवारण शनिमन्त्र प्रभेदाये तैर्युक्तं यतस्तवं शुभम् प्रतिनाम चतुर्थन्तं नमोऽन्तं मनुनायुतं श्रीशङ्कर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद् गुह्यतमं दिव्यं सर्वलोकोपकारकम् शनिमृत्युञ्जय स्तोत्रम् प्रवक्ष्यामि तवधुना सर्वमङ्गलमाङ्गल्यम् सर्वशत्रुविमर्दनम् सर्वरोगप्रशमनम् सर्वापद्विनिवारणम् शरीरारोग्यकरणम् आयुर्वृद्धिकरम् नृणाम् यदि भक्तासि मे गौरी गोपनीयम् प्रयत्नतः गोपितम् सर्वतन्त्रेषु तच्छृणुस्व महेश्वरी ऋषिन्यासम् करन्यासम् देहन्यासम् समाचरेत् महोग्रम् मूर्ध्नि विन्यस्य मुखे वैवस्वतम् न्यसेत् गले तु विन्यसेन मन्दम् बाह्वोर्महाग्रहम् न्यसेत् हृदि न्यसेन महाकालम् गुह्ये कृशतनुम् न्यसेत् जान्वो मृडुत्तचरम् न्यस्य
पादयोस्तोषणेश्चरम् एवं न्यासविधि कृत्वा पश्चात्कालात्मनः शनेः न्यासं ध्यानं प्रवक्ष्यामि तनौ श्यार्वा पठेन्नरः कल्पादियुगभेदाश्च कराङ्गन्यासरूपिणः कालात्मनो न सेर्गात्रे मृत्युञ्जय नमोऽस्तु ते मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः भावयेत् प्रभवाब्दब्दान् शीर्षे कालजिते नमः नमस्ते नित्यसेव्याय विन्यसेदयने भ्रुवोः सौरगे च नमस्तेस्तु गण्डयोर्विन्यसेद्रतोन् श्रावणं भावयेत् दक्षिणोर् नमः कृष्णनिभाय च महोग्राय नमो भार्द्रम् तथा श्रवणयोर्न्यसेत् नमो वै दुर्निरीक्ष्याय चाश्विनं विन्यसेन्मुखे नमो नीलमयूखाय ग्रीवायां कार्तिकं न्यसेत् मार्गशीर्ष न्यसेत् बाह्वोर् महारौद्राय ते नमः ऊर्ध्वलोकनिवासाय पौषं तु हृदये न्यसेत् नमः कालप्रबोधाय माघं वैचोदरे न्यसेत् मन्दगाय नमो मेढे न्यसेर्द्वफाल्गुनं तथा ऊर्वोन्यसेत् चैत्रमासं नमः शिवोऽस्वभाय च वैशाखं विन्यसेज्ज्वान्मोर् नमः संवर्तकाय च जङ्गयोर्भावज्येष्ठं भैरवाय नमस्तथा आषाढं पद्योश्चैव शनये च नमस्तथा कृष्णपक्षं च क्रूराय नमः आपादमस्तके न्यसेदार्षेर्सत्पादान्ते शुक्लपक्षं ग्रहाय च नैसेन्मूलं पादयोश्च ग्रहाय शनये नमः नमः सर्वजिते चैव तोयं सर्वाङ्गुलौ न्यसेत् न्यसेर्गुल्फद्वये विश्वं नमः शुष्कतराय च विष्णुभं भावगेज्जङ्घो भये शिष्टतमाय ते जानुद्वये धनिष्ठां च न्यसेत् कृष्णरुचे नमः ओरोद्वये वारुणार्ण्य न्यसेत् कालभृते नमः पूर्वभाद्रं न्यसेन्मेढे जटाजूटधराय च पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा रेवतीं च न्यसेन्नाभो नमो मन्दचराय च गर्भदेशे न्यसेद्यस्त्रं नमः श्यामतराय च नमो भोगिस्रजे नित्यं यममस्तनयुगे न्यसेत् नेसत्कृत्तिकां हृदये नमस्तैलप्रियाय च रोहिणीं भावयेद्धस्ते नमस्ते खड्गधारिणे मृगं न्यसेतद्वाम हस्ते त्रिदण्डोल्लसिताय च दक्ष्योर्ध्वभावयेद्रौद्रं नमो वै बाणधारिणे पुनर्सोद्ध्वमूर्ध्व नमो वै चापधारिणे तिष्यं न्यसेद्दक्षबाहौ नमस्ते हरमन्यवे सार्पं न्यसेद्वामबाहौ चोग्रचापाय ते नमः मघां विभावयेत्कण्ठे नमस्ते भस्मधारिणे मुखे न्यसेद्भर्गक्ष च नमः क्रूरग्रहाय च भावयेद्दक्षिणासाय मर्यमाणश्च योगिने भावयेद्वामनासायां हस्तर्क्ष्यं धारिणे नमः त्वाष्ट्रं न्यसेक्षक्षकर्णे कृसन्रान्न प्रियायते स्वातिं न्येसद्वामकर्णे नमो ब्रह्ममयायते विशाखां च दक्षनेत्रे नमस्ते ज्ञानदृष्टये मैत्रं न्यसेद्वामनेत्रे नमोऽन्धलोचनायते शाक्रं न्यसेच्च शिरसि नमः संवर्तकाय च विष्कुम्भं भावयेच्छीर्षे सन्धौ कालायते नमः प्रीतियोगं भ्रुवोः सन्धौ महामन्दं नमोऽस्तु ते नेत्रयोः सन्ध्यावायुस्मा द्योगं भीष्मायते नमः सौभाग्यं भावयेन्नासा सन्धौ फलाशनाय च शोभनं भावयेत्कर्णे सन्धौ पिण्यात्मने नमः नमः कृष्णयाति गण्डं हनुसन्धौ विभावयेत् नमो निर्मांसदेहाय सुकर्माणं शिरोधरे धृतिं न्यसेद्दक्षबाहौ पृष्ठे छायासुताय च तन्मूलसन्धौ शूलं च न्यसेदुग्राय ते नमः तत्कूर्परे न्यसेद्दण्डे नित्यानन्दाय ते नमः वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत्
ध्रुवं तङ्गुली स्मूलसन्धौ कृष्णाय ते नमः व्याघातं भावगे ध्वाम बाहुपृष्ठे कृशाय च हर्षणं तन्मूलसन्धौ भूतसन्तापिने नमः तत्कूर्परे निषेद्वज्रम् सानन्दाय नमोऽस्तु ते सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्नये नमः व्यतिपातं कराग्रेषु न्यसेत्कालकृते नमः वरीयान्सं दक्ष्यपार्श्व सन्धौ कालात्मने नमः परिघं भावगे ध्वाम पार्श्वसन्धौ नमोऽस्तु ते न्यसेदक्षोरुसन्धौ च शिवं वैकालसाक्षिणे तज्जानौ भावयेत् सिद्धिं महादेहाय ते नमः साध्यं न्यसेच्च तर्गुल्फा सन्धौ घोराय ते नमः न्यसेत्तं तदङ्गुली सन्धौ शुभं रौद्राय ते नमः न्यसेद्वामारुसन्धौ च शुक्लकालविदे नमः ब्रह्मयोगं च तज्जानो न्यसेत् सद्योगिने नमः ऐन्द्रं तर्गुल्फसन्धौ च योगाधीशाय ते नमः न्यसेत्तदङ्गुली सन्धौ नमो भव्याय वैद्रितीं चर्मणे भवकर्णं भावगेद्दज्जने नमः बालवं भावगेद्रक्ते संहारक नमोऽस्तु ते कौलवं भावगेद्दस्त्री नमस्ते सर्वभक्षणे तैत्तिलं भावगे नमसि आममांसप्रियाय ते करं न्यसेद्वपायां च सर्वग्रासाय ते नमः न्यसेद्वणिजं मज्जायां सर्वान्तक नमोऽस्तु ते वीर्ये विभावगे द्विष्टिं नमो मन्युग्रतेजसे रुद्रमित्रापित्रवसु वारिण्येताश्च पञ्च च मुहूर्ताश्च दक्षपाद नखेषु भावगे नमः खगेशाय च खस्थाय खेचराय स्वरूपिणे पुरोहुतशक्तमखे विश्ववेधो विधुस्तथा मुहूर्ताश्च वामपाद नखेषु भावगे नमः सत्यव्रताय सत्याय नित्यसत्याय ते नमः सिद्धेश्वर नमस्तुभ्यां योगेश्वर नमोऽस्तु ते वह्निनक्तञ्चराश्चैव वरुणार्य मयूरोर्कान् मुहूर्ताश्च दक्षहस्त नखेषु भावगे नमः लग्नोदयाय दीर्घाय मार्गिणे दक्षदृष्टये वक्राय चातिक्रूराय नमस्ते वामदृष्टये वामहस्तनखेष्वन्त्य वर्णेशाय नमोऽस्तु ते गिरिशागिर्बुद्ध्यपूषाज पस्पदृष्टाश्च भावगे राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे राशिनाथाय राशीनां फलदात्रे नमोऽस्तु ते यमाग्निचन्द्राद्यतिज विधात्रिश्च विभावगे ऊर्ध्वं हस्त दक्षनखे वत्यकालाय ते नमः तुलोचस्थाय सौम्याय नक्रकुम्भग्रहाय च समीरत्पष्टजीवाश्च विष्णुतिग्माद्युतिन्यसेत् ऊर्ध्ववामहस्त नखेष्वन्यग्रह निवारिणे तुष्टाय च वरिष्ठाय नमो राहुसखाय च रविवारं ललाटे च न्यसेद्भीमदृशे नमः सोमवारं न्यसेद्दास्ये नमो मृतप्रियाय च भामवारं न्यसेत् स्वान्ते नमो ब्रह्मस्वरूपिणे मेढं न्यसेत् सौम्यवारं नमो जीवस्वरूपिणे वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे भृगुवारं मलद्वारे नमः प्रलयकारिणे पादयोः शनिवारं च निर्मांसाय नमोऽस्तु ते घटिका न्यसेत् केशेषु नमस्ते सूक्ष्मरूपिणे कालरूपिन्नमस्तेस्तु सर्वपापप्रणाशकः त्रिपुरस्य वदार्थाय शम्भुजाताय ते नमः नमः कालशरीराय कालरुन्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय वनाद्यन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषादि महाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दातारं सर्वभव्यानां भक्तानामभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं हर्तारं ग्रहजातानां फलानामघकारिणां
मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् सर्वेषामेव भूतानां सुखदं शान्तम् अव्ययम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कारणं सुखदुःखानां भावाभावस्वरूपिणम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् अकाल मृत्युनिवारणम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालरूपेण संसार भक्षयन्तं महाग्रहम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् दुर्निरीक्ष्य स्थूलरोमम् भीषणं दीर्घलोचनम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालस्य वशगाः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरम् कालदेव जगत् सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्माग्रहदेवता चण्डीशो रुद्रडाकिन्या क्रान्तश्चण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः चण्डीश शुकसंयुक्तो जिह्वया ललितः पुनः शतजस्तामसेशोभिः स्थिरात्मा विद्युतायुतः नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यन्तेष्टोत्तरशतं मनुमेनं जपेन्नरः यः पठेत् शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्योर्भयं नैव शतवर्षावधिप्रिये ज्वराः सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुकाः दिवा सौरीं स्मरेत्रात्रौ महाकालं यजन् पठेत् जन्मर्क्षे च यदा सौरिर्जपेदेत्तत्सहस्रकम् वेदगे वामवेदे वा जपेद्वर्धसहस्रकम् द्वितीये द्वादशे मन्दे तनो वाचाष्टमेऽपि वा तत्तद्राशो भवेद्यावत् पठेत्तावद्दिनाविधि चतुर्थे दशमे वापि सप्तमे नौ पञ्चमे गोचरे जन्मलग्नेशे दशाश्वन्तरदशासु च गुरुलाघवज्ञानेन पठेदावृत्तिसङ्ख्यया शतमेकं त्रयमवाथ शतयुग्मं कदाचन आपदस्तस्य नश्यन्ति पापानि च जयं भवेत् महाकाललयापीठे यथवा जलसन्निधौ पुण्यक्षेत्रे सत्थमूले तैलकुम्भाग्रतो गृहे नियमेनैकभक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहम् परम स्वस्त्ययनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधम् कालक्रमेण कथितं न्यासक्रमसमन्वितं प्रातः काले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयं नाग्नितो न जलाद्वायोर्देशे देशान्तरेऽथवा नाकाले मरणं तेषां नापमृत्युभयं भवेत् आयुर्वर्षशतं शाग्रं भवन्ति चिरजीविनः नातः परतरं स्तोत्रं शनितुष्टीकरं महत शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मनो हितं कथनीयं महादेवी नैवा भक्तस्य कस्यचित्